ஸ்ரீ குருபியோ நமக. அனைவருக்கும் நமஸ்காரம். புராணத்தில் தனது பக்தனின் வாக்கை மெய்ப்பிக்க தூணை பிளந்து கொண்டு வந்து அந்த பக்தனை காத்தவர் ஸ்ரீ லட்சுமி நரசிம்மர். தீமைகளை வேறறுப்பதற்கென்றே தோன்றியவரான நரசிம்மமூர்த்தியை புகழ்ந்து ஈஸ்வரன் இயற்றியது மந்திரராஜபத ஸ்தோத்திரம். இதை பக்தியுடன் துதிப்பதால் நமது எத்தகைய பிரச்சனையும் தீரும். கடன், நோய், வழக்கு போன்றவை எந்த ஒரு மனிதனுக்கும் ஏற்படக்கூடாத ஒன்று. இந்த மூன்றும் யார் ஒருவருக்கும் உடல் அளவிலும் மனதளவிலும் மிகுந்த துன்பத்தை தருவதாகும். ஒரு மனிதனின் ஜாதகத்தில் 6வது இடம் என்பது நோய், கடன், எதிராளி, வழக்கு போன்றவற்றை பற்றி கூறும் ஒரு வீடு. இந்த 6ஆம் இடத்தில் பாதகமான கிரகங்கள் ஏதேனும் இருந்தால் மேற்கூறிய பாதிப்புகளை ஏற்படுத்தும் என்று சொல்வர். ஆனால் பலருக்கும் ஜாதகத்தில் இந்த இடம் நல்ல நிலையில் இருந்தாலும் மேற்சொன்னதில் எல்லா பிரச்சனைகளும் இருக்கும். அப்படிப்பட்டவர்களும் துதிக்க வேண்டியது ஸ்ரீ மந்திரராஜபத ஸ்தோத்திரம். ஸ்ரீ நரசிம்ம மகா மந்திரம் உள்ளிட்டது மந்திரங்களுக்கெல்லாம் ராஜா என்று போற்றப்படக்கூடிய இந்த துதியை இந்த சுவாதி நட்சத்திர தினத்தில் சொல்ல பலன் பன்மடங்கு. நம்ம ஸ்தோத்திரத்தை 3 முறை பாராயணம் செய்யலாம். ஸ்ரீ நரசிம்ஹ மந்திரராஜபத ஸ்தோத்திரம். அத ஸ்ரீ மந்திரராஜபத ஸ்தோத்திரம். பார்வத்யுவாச்ச மந்த்ராணாம் பரமம் மந்திரம் குஹ்யானாம் குஹ்யமேவ ச ப்ரூஹி மே நாரசிம்ஹஸ்ய தத்வம் மந்திரஸ்ய துர்லபம். சங்கர உவாச்ச விருத்தோத்புல்ல விஷாலாக்ஷம் விபக்ஷக்ஷய தீக்ஷிதம் நிநாதத்ரஸ்த விஸ்வாண்டம் விஷ்ணுமுக்ரம் நமாம்யகம் சர்வைரவத்யதாம் பிராப்தம் சபலௌகம் திதே சுதம் நகாக்ரைஷகலீ சக்ரே யஸ்தம் வீரம் நமாம்யகம் பதாவஷ்டப்த பாதாளம் மூர்தா விஷ்டத்ரிவிஷ்டபம் புஜ பிரவிஷ்டாஷ்டதிஷம் மகாவிஷ்ணும் நமாம்யகம் ஜோதிம்ஷ்யர்க்கேந்து நக்ஷத்ர ஜ்வலநாதீன்யனுக்ரமாத் ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यकं सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम्। नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंशं तं नृसिंहं नमाम्यकं यन्नाम स्मरणाद् भीता भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यकं सर्वेऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यकं साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं भक्तानां नाशयेद्यस्तु मृत्युं नमाम्यकं नमस्कारात्मकं यस्मै विदायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामानश्नन्तं तं नमाम्यकं दासभूता स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यकं शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं त्रिसन्ध्यं यः पठेत् तस्य श्रीविद्यायुश्च वर्धते। पार्वत्युवाच मन्त्राणां परमं मन्त्रं गुह्यानां गुह्यमेव च ब्रूहि मे नारसिंहस्य तत्त्वं मन्त्रस्य दुर्लभम्। शङ्कर उवाच वृत्तोत्पुल्ल विशालाक्षं विपक्षक्षय दीक्षितं निनादत्रस्त विश्वाण्डं विष्णुमुग्रं नमाम्यकं सर्वैरवद्यतां प्राप्तं सबलौघं दिते सुतं नकाग्रैषकली चक्रे यस्तं वीरं नमाम्यकं पदावष्टब्ध पातालं मूर्धा विष्टत्रिविष्टपं भुज प्रविष्टाष्टदिशं महाविष्णुं नमाम्यकं ज्योतिंष्यर्केन्दु नक्षत्र ज्वलनादीन्यनुक्रमात् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यकं सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम्। नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंशं तं नृसिंहं नमाम्यकं यन्नाम स्मरणाद् भीता भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यकं सर्वेऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यकं साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं भक्तानां नाशयेद्यस्तु मृत्युं नमाम्यकं नमस्कारात्मकं यस्मै विदायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामानश्नन्तं तं नमाम्यकं दासभूता स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यकम्। नमाम्यहं। शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं त्रिसन्ध्यं यः पठेत् तस्य श्रीविद्यायुश्च वर्धते। पार्वत्युवाच मन्त्राणां परमं मन्त्रं गुह्याणां गुह्यमेव च ब्रूहि मे नारसिंहस्य तत्त्वं मन्त्रस्य दुर्लभम्। शङ्कर उवाच वृत्तोत्फुल्लविशालाक्षं विपक्षक्षयदीक्षितं निनादत्रस्तविश्वाण्डं विष्णुमुग्रं नमाम्यहं। सर्वैरवध्यतां प्राप्तं सबलौघं दिते सुतं नकाग्रैशकलीचक्रे यस्तं वीरं नमाम्यहं। पदावष्टब्धपातालं मूर्धाविष्टत्रिविष्टपं भुजप्रविष्टाष्टदिशं महाविष्णुं नमाम्यहं। ज्योतिंष्यर्केन्दुनक्षत्रज्वलनादीन्यनुक्रमात् ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहं। सर्वेन्द्रियैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम्। नरवत्सिंहवच्चैव यस्य रूपं महात्मनः महासटं महादंशं तं नृसिंहं नमाम्यहं। यन्नामस्मरणाद्भीता भूतवेतालराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहं। सर्वेऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टो यस्तं भद्रं नमाम्यहं। साक्षात् स्वकाले सम्प्राप्तं मृत्युं शत्रुगणान्वितं भक्तानां नाशयेद्यस्तु मृत्युं नमाम्यहं। नमस्कारात्मकं यस्मै विधायात्मनिवेदनं त्यक्तदुःखोऽखिलान् कामानश्नन्तं तं नमाम्यहं। दासभूता स्वतः सर्वे ह्यात्मानः परमात्मनः अतोऽहमपि ते दासः इति मत्वा नमाम्यहम्। शङ्करेणादरात् प्रोक्तं पदानां तत्त्वमुत्तमं त्रिसन्ध्यं यः पठेत् तस्य श्रीविद्यायुश्च वर्धते। इति श्रीशङ्करकृत श्रीनरसिंहमन्त्रराजपदस्तोत्रम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्।